अभिवादे अहमस्मि लता। अत्र भवतां स्वागतम्। एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे अथ प्रमुखाः वार्ताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य राष्ट्रीय चलच्चित्र पुरस्कारान् प्रदद्यात्। शाहरुख खान, विक्रांत मैसी इत्येताभ्याम् उत्कृष्टाभिनेत्रीत्वेन अथ रानी मुखर्जी इत्येतस्यै प्रदद्यात् असौ उत्कृष्टाभिनेत्र्याः पुरस्कारान्। केन्द्रीय गृहमन्त्री अमित शाह अद्य गुजरात राज्ये विभिन्न विकास परियोजनानां कुर्यात् शुभारम्भम्। अहमदाबाद नगर निगमस्य विभिन्नानां कार्याणां कुर्यात् समीक्षोपवेशनम् असौ। विदेशमन्त्रिणः डॉक्टर एस जयशंकरस्य संयुक्तराष्ट्रमहासभायाः पृथक् संयुक्तराज्यामेरिकीय विदेशमन्त्रिणा समं संवादः। व्यापार, रक्षोर्जा सहितेषु प्रमुखक्षेत्रेषु रणनीतिकसहयोगसमेधने चर्चा। शारदीयनवरात्रस्य अद्य द्वितीयं दिनं मातुः दुर्गायाः द्वितीयं ब्रह्मचारिणीस्वरूपं सम्पूज्यते। अद्य आदिशक्तेः जयकारैः गुञ्जितानि देवीमन्दिराणि। अन्ते तावत् एशिया कप इत्येतस्यां क्रिकेट प्रतियोगितायाम् अद्य श्रीलंका पाकिस्तान दलयोः मध्ये स्पर्धा। दलद्वयमपि जेतुं प्रयतेत। तावत् सुपर 4 इत्येतस्य आरम्भिके द्वन्द्वे दलद्वयेन अपि पराजयः प्राप्तः आसीत्। इदानीं वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी तीर्थयात्रा कायाकल्प आध्यात्मिक रिक्त संवर्धनाभियानं प्रसाद इत्येतस्याः योजनायाः अन्तर्गतं माताबाड़ीत्यत्र मातुः त्रिपुरा सुन्दरी मन्दिरपरिसरस्य विकासकार्यस्य उद्घाटनं कृतवान्। एतत् मन्दिरं त्रिपुरायाः गोमती जनपदस्य उदयपुरनगरे स्थितेषु प्राचीनेषु 51 शक्तिपीठेषु एकतमम् अस्ति। यद्धि पर्यटनं संवर्धयितुम् आजीविका व्यापारावसरप्रदानं च समेत्य क्षेत्रस्य समग्रे सामाजिकार्थिक विकासे महत्वपूर्णां भूमिकां निभालयिष्यति। इतः पूर्वम् अरुणाचलप्रदेशस्य यात्रायाम् ईटानगरं सम्प्राप्तस्य प्रधानमन्त्रिणः नरेन्द्रमोदिनः भव्यं स्वागतं समाचरितम्। प्रधानमन्त्रिणः अभिनन्दनार्थं मार्गेषु महान् जनसमूहः दृष्टिं गतः। तावत् प्रधानमन्त्री नरेन्द्रमोदी अपि समेषाम् अभिवादनं सहर्षं स्वीकृतवान्। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी अरुणाचलप्रदेशस्य ईटानगरे एकां प्रदर्शनीम् अवलोक्य आपणिकैः समं संवादमपि कृतवान्। तत्रैव प्रधानमन्त्री मोदी अरुणाचलप्रदेशस्य ईटानगरे एकां प्रदर्शनीम् अवलोक्य आपणिकैः समं संवादमपि कृतवान्। प्रधानमन्त्री नरेन्द्र मोदी अरुणाचलप्रदेशस्य ईटानगरे 51 कोटितः अधिकम् अवलम्ब्य विकासपरियोजनानां शुभारम्भं शिलान्यासं च कृतवान्। एतासु परियोजनासु प्रमुख जलविद्युत् परियोजनाद्वयस्य आधारशिला अपि समाहिता अस्ति। तत्रैव प्रधानमन्त्री तवांग इत्यत्र अत्याधुनिकसम्मेलनकेन्द्रस्य आधारशिलाम् अपि स्थापितवान्। एतेन सममेव प्रधानमन्त्री मोदी तत्र अनेकासाम् आधारभूतसंरचना संवलितानां परियोजनानामपि शुभारम्भं कृतवान्। एताः परियोजनाः सम्पर्क, स्वास्थ्य, महिला कल्याणैः सम्बद्धाः सन्ति। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् अरुणाचलस्य भूमिः देशभक्तेः भूमिः अस्ति। असौ कथितवान् यत् अरुणाचलप्रदेशस्य प्रत्येकमपि जनः शौर्यस्य प्रतीकभूतः अस्ति। कांग्रेस जैसे दल सोचते थे कि अरुणाचल में इतने कम लोग हैं, लोकसभा की 2 ही सीटें हैं, तो क्यों अरुणाचल पर ध्यान दिया जाए। कांग्रेस की सोच का अरुणाचल को, पूरे नॉर्थ ईस्ट को बहुत नुकसान हुआ। हमारा पूरा नॉर्थ ईस्ट विकास में बहुत पीछे छूट गया।
राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य 170 राष्ट्रियचलच्चित्रपुरस्कारान् प्रदद्यात्। दिल्लीस्थिते विज्ञानभवने एषः पुरस्कारप्रदानसमारोहः समायोजितः भवेत्। शाहरुख खान, विक्रांत मैसी, रानी मुखर्जी इत्येतेभ्यः उत्कृष्टाभिनयार्थं पुरस्कारप्रदानम् अद्य भवेत्। अथ 23-2000 दादासाहेब फाल्के पुरस्कारमपि मोहनलालवर्यः अद्य एव प्राप्नुयात्। कार्यक्रमे एतस्मिन् अनेके गणमान्याः उपस्थिताः भवेयुः इत्यवधेयम्। केन्द्रीय गृहसहकारिता मन्त्री अमित शाह अद्य गुजरात यात्रायां स्यात्। तत्र हि असौ गुजरात राज्ये विभिन्नेषु कार्यक्रमेषु सहभागितां कुर्यात्। सहैव गृहमन्त्री गान्धीनगरे एक पेड़ मां के नाम इत्येतस्य अभियानस्य अन्तर्गतं वृक्षारोपणं समाचर्य ऐषमः स्टार्टअप कॉन्क्लेव इत्येतस्य सम्मेलनस्यापि उद्घाटनं कुर्यात्। ततः परम् अमित शाह गान्धीनगरस्य सर्किट हाउस इत्यत्र अहमदाबाद नगर निगमगतानां विभिन्नानां कार्याणां समीक्षोपवेशनं कुर्यात्। सायंकाले नवरात्रस्य शुभे अवसरे गृहमन्त्री माणसास्थलस्य बहुचरमातुः मन्दिरे पूजानुष्ठानं समाचरेत्। तत्रैव माणसास्थले सरदार पटेल वर्यस्य प्रतिमायाः अनावरणमपि कुर्यात्। सममेव गान्धीनगरे असौ केसरिया गरबा नवरात्रेः उत्सवे सहभागितामपि कुर्यात्। संयुक्त राष्ट्र महासभायां सहभागितां समेत्य संयुक्त राज्य अमेरिकीय विदेशमन्त्रिणा समं विदेशमन्त्रिणः डॉक्टर एस जयशंकरस्य संवादक्रमः निर्धारितः अस्ति। ऊर्जा रक्षा व्यापार सहितेषु प्रमुखक्षेत्रेषु रणनीतिक सहयोग समेधने चर्चा तत्र जायेत इति कथ्यमानमस्ति। मोरक्को देशस्य यात्रायां गतः रक्षामन्त्री राजनाथ सिंहः रबात् स्थले मोरक्को देशस्य रक्षामन्त्रिणा अब्देल लतीफ लौदियी इत्येतेन समं रबात् स्थले रक्षासहयोगमालक्ष्य सन्धिज्ञापनपत्रे हस्ताक्षरं कृतवान्। पक्षद्वयेन आतंकवाद निरोध, सामुद्रिक सुरक्षा, शान्ति स्थापना, सैन्यचिकित्सा, प्रशिक्षणोद्योग सहभागितायाः च संवर्धनदिशि व्यापक प्रारूपे सहमतिः प्रकटिता। अद्य आयुर्वेद दिवसः अस्ति। अधिविश्वम् एतस्य आचरणम् अद्य भवेत्। आयुर्वेदः तादृशं शास्त्रमस्ति येन प्रत्येकं जनः लाभान्वितः भवति। वस्तुतः आयुर्वेद दिवसाचरणस्य किञ्चन कारणं भवति। सेप्टेम्बर् मासस्य 23 दिनाङ्के एव किमर्थम् एषः दिवसः आचर्यते एतस्मिन् विषये अथ आयुर्वेदस्य माहात्म्यं विज्ञापितवती प्रोफेसर श्री विद्या सुब्रह्मण्यम वर्या। आयुर्वेद ये एक जीवन जीने का तरीका है जो व्यक्ति के हर एक पहलुओं को छूता है। आयुर्वेद बताता है क्या करना चाहिए, क्या नहीं करना चाहिए। ये एक साइंस के ऊपर एक शास्त्र का स्वरूप ले लेता है। और ये दिन इसलिए महत्वपूर्ण है क्योंकि ये इक्विनॉक्स है जिस दिन और रात दोनों समान रूप से होंगे। ये समानता हमारे लिए इसलिए जरूरी है क्योंकि आयुर्वेद भी साम्य को बताने वाला एक शास्त्र है। जब व्यक्ति के सारे धातु साम्यावस्था में होते हैं उस व्यक्ति में स्वस्थ व्यक्ति के सारे लक्षण मौजूद होते हैं। आयुर्वेद को हमें चुनना चाहिए, आयुर्वेद का अनुभव हमें करना चाहिए क्योंकि ये हमारी धरोहर है, ये हमारे भारतीय ज्ञान परंपरा का एक प्रवाह है जिसमें हम सबको डुबकी लगाकर अपने जीवन को धन्य करना चाहिए। वैश्विक स्तरे आयुर्वेदस्य अभिज्ञानम् अनुदिनं वर्धमानमस्ति। 17-2000 वर्षे यत्र एतस्य दिवसस्य आचरणे केवलं 24 देशाः सहभागिनः आसन् तत्रैव सहभागिदेशानां संख्या साम्प्रतं समेध्य 150 संवृत्ता। ऐषमः च आयुर्वेद दिवसस्य विषयः अस्ति आयुर्वेदः प्रत्येकं जनाय पृथिव्याः कल्याणाय च। वैश्विक स्तरे आयुर्वेदस्य प्रतिष्ठाम् अथ तद्गतं वैशिष्ट्यं संस्कृतेन प्रबोधितवान् आचार्यः सुधिष्ठकुमार मिश्रः। आयुर्वेदस्य वैश्विक मान्यता प्राप्यमाना अस्ति। एतस्य कानिचन उदाहरणानि सन्ति। WHO इत्यत्र इंटरनेशनल क्लासिफिकेशन ऑफ डिजीज इत्यत्र पारंपरिक चिकित्सा रूपेण आयुर्वेदस्य किञ्चन मॉड्यूल स्वीकृतमस्ति। येन वैश्विक स्तरे प्राचीन परंपरायाः चिकित्सा परंपरायाः तत्र महत्त्वं द्योतितं भवति। एवमेव ग्लोबल ट्रेडिशनल मेडिसिन सेंटर भारत शासनस्य आयुष मंत्रालयस्य
अपि च तत्र जामनगर गुजरात इत्यत्र स्थापितमस्ति, यत्र विश्वस्य वैश्विक स्तरे नैकानि शोधकार्याणि सम्पद्यन्ते। तत्र एतस्य मान्यता अपि वैश्विक स्तरे भवति। आयुर्वेदस्य जीवनशैली अंगीकृत्य सर्वे अपि भारतीयाः विश्वे विद्यमानाः सर्वे जनाः तत्र आयुर्वेदं पोषयन्तः स्वीकुर्वन्तः सन्ति। अद्य विश्व सांकेतिक भाषा दिवसः आचर्यमाणः अस्ति। सांकेतिक भाषायाः प्रयोगः बधिरजनैः सह सम्पर्कार्थं भवति। आधुनिक सांकेतिक भाषायाः समारम्भः 18 शताब्द्याम् अभवत्। तदा प्रभृति बधिर शिक्षार्थं विशेष केन्द्राणां स्थापना जाता। भारते प्रायः 2.5 कोटि संख्याकाः बधिरजनाः सन्ति। सांकेतिक भाषायाः महत्त्वख्यापनाय बधिर समुदायस्य च अधिकाराणां विषये जागरूकता वर्धनाय च विश्व सांकेतिक भाषा दिवसः प्रतिवर्षं सेप्टेम्बर् मासस्य 23तमे दिनाङ्के आचर्यते। अद्य शारदीय नवरात्र पर्वणः द्वितीयः दिवसः अस्ति। मातुः द्वितीय स्वरूपस्य ब्रह्मचारिण्याः आराधनम् अद्य क्रियते। प्रातः दिल्ली स्थिते छत्तरपुर मन्दिरे, झण्डेवालन मन्दिरे च मातुः विशेष पूजनम् अनुष्ठीयमानमस्ति। ब्रह्मचारिणी तपोज्ञानत्यागादीनां देवी अस्ति। कथ्यते यत् मातुः ब्रह्मचारिणी स्वरूपस्य पूजनेन मनुष्ये त्यागस्य, नैतिकतायाः, संयमस्य च भावाः वर्धन्ते। एतेन सहैव वार्ता संस्करणमेतत् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् पूर्वं परं दुर्गास्तुतिं शृण्वन्तु भवन्तः, मां च अनुज्ञापयन्तु। भवेत् तावत् शुभं मङ्गलम्। शूलं भुशुण्डी शिरः शङ्खं सन्दधतीं करैस्त्रिनयना सर्वाङ्गभूषावृता यां हन्तुं मधुकैटभौ जलजभोः तुष्टावसुप्ते हरो नीलाश्मद्युतिमास्य पाददशका सेवे महाकालिका। त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधात्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्यायानुच्चाया विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा